ॐ नमः पार्वती पतये हर हर महादेव। अथ रुद्राष्टाध्यायी अंतर्गत रुद्रशान्ति अध्यायः। हरि ॐ मारीचं वाचं प्रपद्ये मनोजजुः प्रपद्ये सामपुराणां प्रपद्ये चक्षुः तरोत्रं प्रपद्ये वागोजः सहौजो मायिप्राणापानौ जन्मे छिदरं चक्षुको हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जस्पतिः। मनसान्तरे गायत्री मंत्रम् एकवारं जपेत। कायानश्चितर आभुवदूति सदा वृधाः सखा काया साचिष्ठाया वृता कस्तवोऽस्तियो नामदानामगुंहिष्ठो मत्सदन्धसः दृढाचिदारुजे वसु अभिकुणाः सखीनामभिता चारित्रणीणां शतं भवास्युतिभिः काया त्वन्न उद्याभिपरमन्दसे बृखन्न कायास्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मितराः संवरुणाः सन्नो भवत्वर्जम सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वाताः पवतागो सन्नस्तपतु सूर्यः सन्नः कानिकरदद्देवाः पर्जन्यो अभिवारेखतु आहानिशं भवन्तु नः सगुं रात्रिः प्रतिधीयताम् सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रवरुणारातहव्या सन्न इन्द्रापूषणा वाजसातौ समिन्द्रा सोमासु विताय संजोः शन्नो देवीरभिष्टाय आपो भवन्तु पीताय संजोरभितरवन्तु नः स्यो न पृथिवीनो भवान् वृक्षरा निवेशनि यच्छानः सर्मसप्रथाः आपोहिष्ठामय भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे जो वः शिवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामभो यस्य क्षयाय जिन्वथ आपो जनयथा च नः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते धृगुं हमामितरस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्ताम्
मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे धृते धृगुंहमाज्योक्ते सन्दृशि जीव्या संज्योक्ते सन्दृशि जीव्या सम्म नमस्ते हरसे शोचिषे नमस्ते अस्त्वर्चिखे अन्यास्ते असमत्तपन्तु हेतयः पावको असमभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्थानयित्नवे नमस्ते भगवन्नस्तु जतः त्वः समीहसे जतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान आप ओषधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जोऽस्मान् द्वेष्टजञ्च वयं दुःखमः तच्चक्षुर्देवहितं पुरस्ताच्छुकरामुच्चरत पश्येम शरदः शतं जीवेम शरदः शतघ्नं शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीनाः स्याम शरदः शतं भूयश्च शरदः शतात् इति रुद्रे शान्ति अध्यायः।